दशकम् 67 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्ना महान्तमापुर्मदमम्बुजाक्ष्यः निलीयते सौ मयि मय्यमायं रमापतेर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमाना निरीक्ष्य गोविन्दतिरोहितो भूः राधाभितां तावद् जातगर्वा अति प्रियां गोपवधूमुरारे भवानुपाधाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापात् समं समेता कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यो विषादमापुर्भगवन्नपारम् आचूतः चम्पककर्णिकार आमल्लिके मालतिबालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादि तास्त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखिपङ्कजाक्ष पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुनातटान्ते तवानुचक्रो किल चेष्टितानि विचिन्त्य भूयोऽपि तथैव मानात् त्वया विमुक्तां तदृशुश्च राधाम् ततः समन्ता विपिने समन्तात् तमोवतारा भदिमार्गयन्त्यः पुनर्विमिश्रा यमुनातटान्ते भृशं विलेपुश्च जगुर्गुणांस्ते तथा व्यतासङ्कुलमानसानां व्रजङ्गनाम्नां करुणैकसिन्धो जगत्त्रयी मोहनात्मा त्वं प्रादुरासीरयिमं दहासि सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानी किं न चक्रोः प्रमदाति भारात् सत्वं कदात् पालय मारुतेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द।